अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। कियत्पर्यन्तम् अभवत् एकवारं वदति कियदभवत् 125 एवं अन्तिमः तत्र नवीनः विषयः आरब्धः इति मन्ये तत्र किमासीत् एकः पूर्वतनविषयः एकनिमेषः अद्य तु 125 तः सत्यं 125 126 127 तत्र समस्तमपि वाग्रूपमस्ति इति विषयः चलति तर्हि तत्र 125 अभवत् अस्तु एकनिमेषम् इदानीं तद् सा सर्वविद्याशिल्पानां कलानां च उपबन्धनी तद्वशात् अभिनिष्पन्नं सर्वं वस्तु विभज्यते इति पर्यन्तं जातं तर्हि तदनन्तरं पुनः अग्रिमः श्लोकः एकनिमेषः 121 अग्रिमः श्लोकं पठामः अग्रिमः श्लोकः अस्ति सैषा संसारिणां संज्ञा बहिरन्तश्च वर्तते तन्मात्रमनतिक्रान्तम् चैतन्यं सर्वजन्तुषु पुनरेकवारं सैषा संसारिणां संज्ञा बहिरन्तश्च वर्तते तन्मात्रामनतिक्रान्तम् चैतन्यं सर्वजन्तुषु एवमस्ति स एषा संसारिणां संज्ञा बहिरन्तश्च वर्तते तन्मात्रम् अनतिक्रान्तं चैतन्यं सर्वजन्तुषु इति अस्ति सैषा संसारिणां संज्ञा बहिरन्तश्च वर्तते तन्मात्रम् अनतिक्रान्तं चैतन्यं सर्वजन्तुषु इति विषयः पूर्वोक्तः विषयः एव अपि च किं च इति उक्तं किं च इति अपि च इत्यर्थः अर्थात् सर्वत्र शब्दानुगमकत्वम् अस्ति इति पूर्वविषयः तत्रैव एतत् उक्तं सा सर्वविद्याशिल्पानां कलानां च उपबन्धनी तद्वशात् अभिनिष्पन्नं सर्वं वस्तु विभज्यते इति सा इत्युक्ते सर्वमूलका इति वाक् सर्वमूलात्मिका वाक् इति पूर्वमेव उक्तं सा एषा पुनरपि तदेव सा एषा संसारिणां संज्ञा तन्मात्रम् अनतिक्रान्तं चैतन्यं सर्वजन्तुषु इति तस्य पदच्छेदः सा एषा संसारिणां संज्ञा सा एषा पूर्वोक्ता सा वाणी सा एषा इति पूर्वोक्ता सा वाणी कारण गतकारिकायामपि तस्याः वाण्याः विषये एव उक्तं तस्मात् सा एषा वाक् सा एषा इत्युक्ते सा एषा वाक् संसारिणां संज्ञा
इत्युच्यते। संसारिणां संसारिणाम् इत्युक्ते प्राणिनाम् इत्यर्थः। प्राणिनां संज्ञा अस्ति, संज्ञा इत्युच्यते। संज्ञा इत्युक्ते चेतनाशक्ति इत्यर्थः। चैतन्यं चेतनाशक्तिः सा एषा वाणी, सा एषा वाणी इति अस्माभिः स्वीकरणीयं। सा एषा वाक् प्राणिनां संसारिणाम् इति सर्वेषामपि प्राणिनां संज्ञा इत्युच्यते। संज्ञा संज्ञा नाम चेतनाशक्तिः चैतन्यम् इत्यर्थः। सा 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 वाक्, सा इत्युक्ते या वाक् पूर्वमुक्तं सा, या पूर्वमुक्तं सा, सा वाक् बहिः अन्तश्च वर्तते। बहिः अन्तश्च वर्तते तच्चैतन्यं स बहिः, अर्थात् सा वाक् बहिः बाह्यस्य लोकव्यवहारस्य साधनं भवति। सा वाणी सा किं भवति? बाह्यस्य लोकव्यवहारस्य साधनं भवति सा वाक्। बाह्यप्रपञ्चस्य यः व्यवहारः भवति, लोकव्यवहारः अस्ति खलु, लोकव्यवहारस्य किं भवति? साधनं भवति। तेन सह अन्तश्च वर्तते। अन्तः कथं वर्तते? सुखदुःखादिसंविद्रूपा वर्तते इति। सा वाणी एव अन्तः सुखदुःखादिरूपेणापि वर्तते, बहिः लोकव्यवहारस्य साधनरूपेणापि वर्तते इत्याशयः। इत्युक्ते पुनः एकवारं सा एषा वाक् संसारिणां संज्ञा इत्युच्यते। सा एव वाक् या सा बहिः, बहिः इत्युक्ते बाह्यस्य लोकव्यवहारस्य साधनं भवति। तेन सह या च अन्तः सुखदुःखादिसंविद्रूपा च वर्तते, सुखदुःखादिरूपेणापि वर्तते। तत्र एवमस्ति। तर्हि इदानीं प्रथमपङ्क्ति, सैषा संसारिणां संज्ञा बहिरन्तश्च वर्तते, तन्मात्रम् अनतिक्रान्तं चैतन्यं सर्वजन्तुषु इति। सर्वजन्तुषु सर्वेषु प्राणिषु इत्यर्थः। सर्वजन्तुषु इत्युक्ते सर्वेषु सर्वेषु प्राणिषु, सर्वजन्तुषु यत् चैतन्यं वर्तते, यत् चैतन्यं, सर्वजन्तुषु यत् चैतन्यं वर्तते तत् इति योजनीयम् अस्माभिः। सर्वजन्तुषु यत् चैतन्यं, यत् इति नास्ति, तद् योजनीयं। सर्वजन्तुषु यत् चैतन्यं वर्तते तत् इति योजनीयं ब्राकेट् मध्ये। अर्थात् सर्वेषु प्राणिषु यत् चैतन्यं वर्तते तद् तन्मात्रम् अनतिक्रान्तम् अनुवर्तते। तन्मात्रां, तन्मात्रम् अथवा तन्मात्राम् इति उभयदापि तन्मात्राम् अनतिक्रान्तम् इति अस्ति। तन्मात्रं नास्ति, तन्मात्राम् अनतिक्रान्तम् इति अस्ति। तन्मात्रां, सर्वजन्तुषु यत् चैतन्यं वर्तते तद् तन्मात्रां, तन्मात्राम् इत्युक्ते वाङ्मात्रां, वाक्स्वरूपाम् इत्यर्थः। वाक्स्वरूपाम् इत्यर्थः। अनतिक्रान्तं वर्तते, अनतिक्रान्तं वर्तते। अनतिक्रान्तं वर्तते इत्युक्ते अर्थात् किं भवति? तद् वाक्स्वरूपं तत्र अनतिक्रम्य, अर्थात् वाक्स्वरूपस्य बहिः किमपि नास्ति, अर्थात् तदेव अनतिक्रान्तम् इत्युक्तम्। अनतिक्रान्तम् इत्युक्ते तद्विहाय अन्यत् किमपि नास्ति, तस्य उल्लङ्घनं कर्तुं न शक्यते, तादृशमस्ति अनतिक्रान्तम् इत्युच्यते। तर्हि अनतिक्रान्तं सा प्राणिविषयः तत्र वाग्रूपानुगमः, अर्थात् तद्विहाय किमपि नास्ति इत्यर्थः। अर्थात् किं वदामः? वाक्स्वरूपस्य अधीनमस्ति सर्वं,
तदनतिक्रम्य किमपि नास्ति इत्यर्थः। अर्थात तस्य वाक्स्वरूपस्य अधीनमस्ति किं प्रपञ्चे सर्वजातिषु यत् चैतन्यं वर्तते तत् चैतन्यं वाक्स्वरूपाधीनमस्ति इत्यर्थः। तत्सर्वं वाक्स्वरूपाधीनमस्ति, तदतिक्रम्य किमपि नास्ति इत्यर्थः। अतिक्रम्य अग्रे किमपि न भवति इत्यर्थः। अर्थात् एवं एकोऽपि प्राणिः नास्ति, तत्र चैतन्यमस्ति परन्तु वाग्मात्रा नास्ति इति तथा न भवति। तदेव तस्य आशयः। अर्थात् प्रपञ्चे एकापि प्राणिः नास्ति, तस्य चैतन्यमस्ति परन्तु तत्र वाग्मात्रा नास्ति इति तथा न भवति। तद् वाङ्मात्राम् अतिक्रम्य किमपि चैतन्यं न तिष्ठति प्रपञ्चे इत्याशयः। तद्विहाय किमपि न भवति इत्यर्थः। तावदेव अस्ति तत्र वक्तव्यम्, अन्यत् किमपि तत्र विवरणं कर्तव्यं नास्ति। इतोपि अग्रे सर्वाः कारिकाः एवं लघु लघु कारिकाः भवन्ति। कारणं मुख्यतः स्फोट शब्द इत्यादि विवरणं तु आल्मोस्ट् तत्र कृतमस्ति, तत्र बहु विवरणं भवति। इदानीम् अग्रे अग्रे कारिकाः एवमेवं प्लैन् कारिकाः भवन्ति, सामान्य विवरणं कुर्वन्ति। तत्र बहु विवरणस्य किमपि तथा नास्ति। तेन कारणेन वयं किञ्चित् वेगेनापि अग्रे गन्तुं शक्नुमः। तर्हि अहं पुनरपि एकवारम् अन्वयं कथयामि। सा एषा संसारिणां संज्ञा, सा एषा वाक् संसारिणां सर्वेषां प्राणिनां संज्ञा चेतनाशक्तिः अस्ति। सा शक्तिः, सा वाक् बहिः अन्तश्च वर्तते। इत्युक्ते सा शब्दशक्तिः बाह्यस्य लोकव्यवहारस्य साधनरूपेण आन्तरिकस्य सुखदुःखादिरूपेण च वर्तते इति अर्थः। वर्तते इति अन्तः बहिश्च सा वाङ्मात्रा अस्ति इति अर्थः। अनन्तरं सर्वजन्तुषु अर्थात् सर्वेषु प्राणिषु यत् चैतन्यं वर्तते तत् मम इंटरनेट फोन मध्ये कनेक्ट कृतवान्, तर्हि फोन यदा आगतं तद् इंटरनेट डिस्कनेक्ट अभवत्। संज्ञा सैषा संसारिणां संज्ञा बहिरन्तश्च वर्तते। बहिरन्तश्च वर्तते। तन्मात्रामनतिक्रान्तम् तन्मात्रामनतिक्रान्तम् चैतन्यं सर्वजन्तुषु चैतन्यं सर्वजन्तुषु। अग्रिमा कारिका एतस्मिन् प्रकरणे एतत् श्लोकत्रयं यतः वागेव संज्ञा ततः इति तत्र अग्रिमः विषयः।
अग्रे तमेव विषयम् अनुवर्तते। कठिनमस्ति, अहं न जानामि किं पठामः। अर्थक्रियासु वाक् सर्वान् अर्थक्रियासु वाक् सर्वान् समीहयति देहिनः। समीहयति देहिनः। तदुत्क्रान्तौ विसप्योऽयम् तद् उत्क्रान्तौ विसंज्ञोऽयम् दृश्यते काष्ठकुड्यवत्। दृश्यते काष्ठकुड्यवत्। पुनरेकवारम्। अर्थक्रियासु वाक् सर्वान् अर्थक्रियासु वाक् सर्वान् समीहयति देहिनः। समीहयति देहिनः। तदुत्क्रान्तौ विसप्योऽयम् तदुत्क्रान्तौ विसंज्ञोऽयम् दृश्यते काष्ठकुड्यवत्। दृश्यते काष्ठकुड्यवत्। अर्थक्रियासु वाक् सर्वान् समीहयति देहिनः। तदुत्क्रान्तौ विसप्योऽयम् दृश्यते यवत्। वाक् सर्वान् देहिनः अर्थक्रियासु समीहयति इति अस्ति। समीहनं नाम चेष्टनं भवति इत्यर्थः। इत्युक्ते लोकव्यवहारस्य कृते उपयुक्ता भवति इत्यर्थः। समीहयति समीहयति इत्युक्ते जलमानया इति प्रेरयति वा वाग्रूपानुषङ्गे एव पदार्थादीनां समीहनं चेष्टनं भवति। वाचैव युक्ताः प्राणिनः चेष्टन्ते इति भावः। इत्युक्ते इदानीं वाक् कथं प्रवृत्तौ भवति इति। यदा कोऽपि कमपि वदति जलमानय इति, जलमानय इति वाग्रूपेण व्यवहारः भवति। तद् वाग्रूपं श्रुत्वा तस्य प्रेरणा भवति, इदानीं जलम् आनेतव्यम्। एवं सः जलम् आनयति। तर्हि तत्र व्यवहारः कथं भवति? व्यवहारः एवं भवति, तत्र तदेव उक्तं जलम् आनय इति। अहमत्र तत्र एतदस्ति, अहं दर्शयामि। एतदेव पुस्तकादेव पठन्नस्मि, नवीनं किमपि नास्ति। तत्र पश्यतु, यदा समीहयति, यदा जलम् आनय इति प्रेरयति, तर्हि वाग्रूपानुषङ्गे एव वाग्रूपेण उच्यते पदार्थादीनां समीहनं चेष्टनं भवति। वाचैव युक्ताः प्राणिनः चेष्टन्ते इति तत्र भावः। इत्युक्ते यदा वयं वदामः जलमानय, तर्हि जलमानय इति यदि वयं वाग्रूपेण प्रयोगं कुर्मः, तत्र पदार्थादीनां समीहनं भवति, चेष्टनं भवति। कोऽपि तत् शृणोति, जलमानेतव्यमिति भावयति, गच्छति, जलमानयति। एतत् सर्वचेष्टनं वस्तुतः वाग्रूपाश्रितम् अस्ति। यदा वदति, सः शृणोति, तदनन्तरम् आनयति। एतत् सर्वचेष्टाः वाचैव युक्ताः प्राणिनः चेष्टन्ते इति भावः। वचसा युक्ताः, वाचैव युक्ता, वाचा एव युक्ताः प्राणिनः चेष्टन्ते। तद्विहाय न। प्राणिनां चेष्टायाः कारणं किमस्ति? शब्दः, वाक् इति तस्य कथनस्य आशयः। तदेव वाक् समीहयति।
अर्थात लोकव्यवहारे उपयुक्ता भवति। कथम उपयुक्ता भवति तद् मया उक्तं। यदा जलमानय घटमानय यत्किमपि वा भवतु तद् यः उच्चारयति तद् अपरः शृणोति, श्रुत्वा तस्य आधारेण चेष्टनं भवति। तर्हि तस्य आशयः वाचैव युक्ताः प्राणिनः चेष्टन्ते इति भावः। तर्हि तत्र तदेव अर्थक्रियासु अर्थक्रिया नाम किमस्ति? अर्थक्रिया नाम लौकिकव्यवहारः। अर्थक्रिया नाम लौकिकव्यवहारः। जलानयनादि जलाहरणादि अर्थक्रियाः लोकव्यवहाराः। लोके यः कोऽपि वा व्यवहारः तत्सर्वम् अर्थक्रिया। कारण तत्र यद् वयं वदामः तस्य अनन्तरं तस्य क्रिया भवति। तस्मात् अर्थक्रिया इत्युच्यते। तर्हि विश्वे सर्व अर्थक्रियासु तत्र किम् आवश्यकम्? अर्थात् वाक् सर्वान् देहिनः, देही देहिनौ देहिनः, सर्वान् देहिनः अर्थात् सर्वानपि वाक् सर्वानपि प्राणीन् देहिनः अर्थक्रियासु सर्वान् देहिनः अर्थक्रियासु किं भवति? वाक् समीहयति। वाक् सर्वान् देहिनः सर्वानपि प्राणीन् अर्थक्रियासु किं करोति? समीहयति। समीहयति इत्युक्ते समीहनं चेष्टनं भवति इत्यर्थः। इत्युक्ते चेष्टन्ते इत्यर्थः वचसा। वाक् सर्वान् देहिनः अर्थक्रियासु समीहयति वचसः कार्यम्। तदुत्क्रान्तौ इत्युक्ते किमस्ति? तदुत्क्रान्तौ इत्युक्ते किं? यदा एवं तत् चैतन्यनाशे इत्यर्थः। यदा चेतना नष्टा भवति तदुत्क्रान्तौ, चैतन्यं यदा नष्टं भवति इति। तदुत्क्रान्तौ इत्युक्ते यदा तदुत्क्रान्तौ इत्युक्ते केवलं किं भवति पुनः? यदि शरीरात् चैतन्यं नष्टं भवति, शरीरात् चैतन्यं नष्टं भवति चेत् किं भवति? अयं काष्ठकुड्यवत् भवति। काष्ठकुड्यवत् इत्युक्ते किमस्ति? काष्ठेन निर्मितं काष्ठ इतिवत् वा भित्ति इव वा भवति। कुड्यं नाम भित्तिका। तत् काष्ठवत् अथवा भित्तिवत् भवति। तस्य किमपि चेतना न भवति। इत्युक्ते विसप्ञः दृश्यते इत्युक्ते सप्ञारहितः दृश्यते अथवा जडरूपेण दृश्यते इत्यर्थः। पश्यतु, यदा वयं वदामः, यदा कश्चन मृतः भवति, कश्चन रामः इति कस्यचित् नाम, सः मृतः भवति, सः जीवति, सः मृतः भवति। यदि सः जीवति चेत् सः बहिर्गतवान् गृहम् आगच्छति चेत् वयं किं वदामः? रामः आगच्छति इति वदामः। यदि सः बहिः हास्पिटल् मध्ये मृतः तर्हि तस्य शरीरम् आनयति, तर्हि वयं वदामः वा रामः आगच्छति इति? न, वयं न वदामः। रामस्य शरीरम् आनयति इति वदामः। प्रयोगं पश्यतु, कथं प्रयोगः परिवर्तनं भवति? रामस्य डेड् बॉडी आनयति। तथा किमर्थं रामः आगच्छति इति न वदति? पूर्वमपि तस्य शरीरमेव आगतम्, इदानीमपि तस्य शरीरमेव आनयति। तर्हि पूर्वं रामः आगच्छति, द्वितीये रामस्य शरीरम् आनयति इति। इत्युक्ते तद् चैतन्यमिति नष्टं भवति, पुनः किमपि नास्ति। चैतन्यं यदा नष्टं भवति तत् केवलं जडं, काष्ठवत्, कुड्यवत्, तस्य किमपि नास्ति। पुनः तस्य मृणाली संगीतं न श्रावयतु, मम संगीतं पर्याप्तम्।
मृणाली भवती मैक् ऑफ करोतु। हा योग्य, कारण सा चलनचित्रगीतं शृणोति इति मन्ये तत्र। अस्तु, तत्र इदानीम् एवमस्ति, अयं काष्ठकुड्यवद् विसप्नः दृश्यते इत्यर्थः। तत्र एवमस्ति, एतत् लोकस्वभावः। रामः वा भवतु, कृष्णः वा भवतु, गोविन्दः वा भवतु, यदि एकवारं चेतना नास्ति, चैतन्यं गच्छति, तर्हि तत् केवलं मांसपिण्डं भवति, तत् केवलं पिण्डं भवति। पुनः तस्य नाम्ना कोऽपि आह्वानं न करोति, सम्बोधनं न करोति, नाम्ना पुनः सम्बोधनं न भवति, पुनः रामः आगच्छति, रामः गच्छति इति प्रयोगः न भवति, तत् केवलं तस्य पिण्डं भवति, शरीरं जडं भवति इति लोकस्वभावः। तदेव वदति, तत् सर्वं चैतन्यमस्ति। तर्हि सर्वासु अर्थक्रियासु वाक् समीहयति तदुत्क्रान्तौ। यदि चैतन्यं यदा नष्टं भवति, गच्छति, अयं पुनः किं भवति? यदा यः चैतन्यवान् आसीत् सः काष्ठकुड्यवत् जडरूपेण भवति, काष्ठकुड्यवत् विसप्ञः दृश्यते। विसप्ञ इत्युक्ते किं भवति? तत्र किं सप्ञा एव नास्ति, चैतन्यमेव नास्ति। सप्ञा इत्युक्ते चैतन्यं, चेतना, पुनः तन्न भवति, चैतन्यमेव पुनः न भवति इत्यर्थः। स समाप्तं भवति इति तावदेव तत्र वक्तव्यमस्ति। अर्थक्रियासु वाक् सर्वान् देहिनः अर्थक्रियासु समीहयति इति एकं वाक्यं। तदुत्क्रान्तौ अयं काष्ठकुड्यवत् विसप्ञः दृश्यते इति अपरं वाक्यं। सिंपल अस्ति, अत्यन्तं सरला कारिका, स्पष्टः अर्थः। अर्थात् सर्वविध सर्वानपि प्राणिविशेषान् जलाहरणादि अर्थक्रियासु वाक् समीहयति, अर्थात् वाचैव युक्ताः प्राणिनः चेष्टन्ते इति भावः। तदुत्क्रान्तौ इति चैतन्यनाशे सति अयं देही व्यवहारयोग्यस्य परिच्छेदस्य अभावात्, पुनः तस्य व्यवहारयोग्यता एव नास्ति, तेन काष्ठकुड्यवत् विसप्ञः दृश्यते, विसप्ञः इति व्यवह्रियते इत्यर्थः। तस्य आशयः। पठामः एकवारम्, अग्रे गच्छामः। अर्थक्रियासु वाक् सर्वान् देहिनः समीहयति देहिनः तदुत्क्रान्तौ विसप्ञोऽयम् दृश्यते काष्ठकुड्यवत्। इदानीम् अस्माकं विषयः अग्रे गच्छति। अग्रिमा कारिका, अग्रिमकारिकायाः विषयः अस्ति इदानीं 128 तः 131 पर्यन्तं शब्दस्य व्यापकत्वं प्रतिपादयति, शब्दस्य व्यापकत्वं प्रतिपादयति। कुतः आरभ्य कियत् पर्यन्तं? कारिकात्रयं 28, 29, 30, 31 कारिका, चतस्रः कारिकाः। शब्द एव सर्वत्र व्यापक परमात्मा अस्ति इत्याशयः। स्वप्नेऽपि वाग्रूपतायाः अनुगमम्। जगत् पूर्णं वाण्याः विकारः एव, शब्द एव परमात्मा इति विषयं प्रतिपादयति अत्र। अर्थात् शब्द एव सर्वत्र व्यापक परमात्मा इति प्रतिपादयितुम् इदानीं कारिकात्रयं, चतुष्टयं, कारिका चतुष्टयम्। वाग्रूपस्य अनुगमकत्वं यदा वयं वदामः, जागृत अवस्थायाम् इदानीं वयम् अर्थक्रियासु सर्वत्र वाग्रूपता अस्ति इति उक्तं, वचसैव सर्वं चलति इति उक्तम्।
केवलं जागृत अवस्थायाम् इति न, तत्र स्वप्नावस्थायामपि वाग्रूपानुगमकत्वम् अस्ति इति वदति अत्र अनया कारिकया। जाग्रदशायां वाग्रूपानुगमकत्वम् उक्त्वा स्वप्नेऽपि वाग्रूपानुगमकत्वम् आह तमाह इति उक्तं। तमाह इत्युक्ते एतत् पश्यतु, जाग्रद्दशायां वाग्रूपानुगमकत्वम् उक्त्वा स्वप्नेऽपि तमाह। इदानीं स्वप्नेऽपि वाग्रूपत्वं तत्र उच्यते। तस्मिन् विषये इदानीम् अग्रिमा कारिकां पठामः। प्रविभागे यथा कर्ता प्रविभागे यथा कर्ता तया कार्ये प्रवर्तते। तया कार्ये प्रवर्तते। अविभागे तथा सैव अविभागे तथा सैव कार्यत्वेन अवतिष्ठते। पुनरेकवारं। प्रविभागे यथा कर्ता प्रविभागे यथा कर्ता तया कार्ये प्रवर्तते। तया कार्ये प्रवर्तते। अविभागे तथा सैव अविभागे तथा सैव कार्यत्वेनावतिष्ठते। कार्यत्वेनावतिष्ठते। एवमस्ति। प्रविभागे यथा कर्ता तया कार्ये प्रवर्तते, अविभागे तथा सैव कार्यत्वेन अवतिष्ठते इति अस्ति। तत्र प्रविभागे, प्रविभागो नाम भागैः सहितः इत्यर्थः। इत्युक्ते एकया दृष्ट्या जाग्रत अवस्थायाम् इत्यर्थः। किमर्थं? तत्र वस्तुतः जाग्रत अवस्थायां कर्ता, कर्म, करणम् इत्यादि विभागीय व्यवहाराः स्वाभाविकः। तदेव प्रविभागः इति। सर्वविभागः भवति, कर्ता भवति, कर्म भवति, सर्वं भिन्नं भिन्नं भवति। कर्ता एकः भवति, कर्म भिन्नं भवति, करणं भिन्नं भवति। एतत् सर्वं प्रविभागः भवति तत्र। तेन कारणेन प्रविभागः इत्युक्ते अत्र जाग्रत अवस्था इत्यर्थः। प्रविभागे इत्युक्ते जाग्रत अवस्थायाम् इत्यर्थः। जाग्रत अवस्थायाः महत्त्वं नाम, वैशिष्ट्यं नाम, जाग्रत अवस्थायां कर्तृ कर्म करण विभागः सम्भवति। तत्र बाह्यस्य सत्त्वात्, कारण बाह्यप्रपञ्चः अस्ति, तत्र बाह्यप्रपञ्चः अस्ति इति कृत्वा तत्र एतत् सर्वं भवति। कारण बाह्यप्रपञ्चे कर्ता अपि अस्ति, कर्म अपि अस्ति, करणमपि अस्ति, सर्वं भवति। तदेव प्रविभागे यथा कर्ता, यथा कर्ता प्रविभागे अर्थात जाग्रत अवस्थायां तया वाचा, तया इत्युक्ते वाचा इत्यर्थः। तया वाचा अर्थात पूर्वोक्त वाक्स्वरूपेण कार्ये प्रवर्तते। कार्ये प्रवर्तते, कार्ये प्रवर्तते इत्युक्ते यदा कर्ता इत्युक्ते देवदत्तादिः, कार्ये प्रवर्तते इत्युक्ते घटादौ प्रवर्तते इत्युक्ते कर्तृकर्म करणादि कार्येषु तेषां व्यवहारः भवति इत्यर्थः। इति प्रथमवाक्यस्य अन्वयः। यथा कर्ता देवदत्तादिः प्रविभागे जाग्रत अवस्थायां तया, तया इत्युक्ते ब्रैकेट मध्ये वाचा, तया वचसा वाचा कार्ये प्रवर्तते। कार्ये प्रवर्तते इत्युक्ते अर्थक्रियासु घटपटादि यत्किमपि तत्र कार्ये प्रवर्तते। तत्र जलानयनं वा घटाहरणं वा जाग्रत अवस्थायाः विषयः।
तर्हि यथा कर्ता प्रविभागे तया वाचा प्रवर्तते तथा तथा इति अविभागे इति तथा वैसे अविभागे तेनैव प्रकारेण अविभागे अविभागे इत्युक्ते स्वप्ने स्वप्नावस्थायाम् अविभाग प्रविभागो नाम जागृत अवस्था अविभागो तत्र विभागः नास्ति तत्र स्वप्ने तु वयमेव स्वप्ने तु कर्ता कर्म करणम् इति भिन्नं भिन्नं नास्ति सर्वं स्वस्य अन्तः एव सर्वं चलति तत्र विभागः नास्ति कर्ता तदनन्तरं कर्म भिन्नं करणं भिन्नम् इति किमपि नास्ति स्वप्ने तु सर्वं स्वस्य अन्तः एव भवति तेन कारणेन तत्र विभागः नास्ति तस्मात् अविभागे इत्युच्यते अविभागे इत्युक्ते स्वप्नावस्थायाम् इत्यर्थः अविभागे इत्युक्ते स्वप्नावस्थायां सैव वागेव कार्यत्वेन अवतिष्ठते सैव स वाग्रूपमेव तत्र कार्यत्वेन अवतिष्ठते भोक्तृभोक्तव्य भोगरूपेण तिष्ठति तस्य अन्ततः स एव वागेव भोक्तृरूपेण भोगरूपेण भोग्यरूपेण च विवर्तते इत्यर्थः तेन कारणेन वयं स्वप्ने अन्येन सह वार्तालापं कुर्मः तर्हि अन्यः भिन्नः अस्ति वा नास्ति पर्वतं पश्यामः कुत्र पश्यामः अस्माकम् अन्तः एव पर्वतं पश्यामः गजं पश्यामः अस्माकम् अन्तः एव गजं पश्यामः तर्हि अस्माकं 5 फीट शरीरस्य अन्तः एतादृश बृहत् गजः कथं भवति तदेव अविभागः इत्युच्यते स एव अविभागः स्वप्नः तत्र भवति तत्र एवमस्ति भोक्ता भोग्यं प्रेरितार्यं च मत्वा सर्वं प्रोक्तं त्रिविधं ब्रह्म चैदत् इति तत्र उक्तं तदेव तत्र विवरणग्रन्थे दृश्यते अर्थात् भोक्तृरूपेण भोग्यतया भोगतया च किं भवति वागेव भवति तत्र तस्य अन्तः अवतिष्ठते वर्तते इत्यर्थः अवतिष्ठते इत्युक्ते तथा विवर्तते इत्यर्थः तत्र पश्यतु एक कारिका तस्य अपर एक श्लोकः तत्र दत्तः अस्ति पश्यतु प्रविभज्य आत्मनात्मानं सृष्ट्वा भावान् पृथक् विधान् सर्वेश्वर सर्वमय स्वप्ने भोक्ता प्रवर्तते इति अस्ति तत्र कथमस्ति यदा जागृत अवस्थायां यथा अस्ति तदा प्रविभज्य आत्मनात्मानं सृष्ट्वा भावान् पृथक् विधान् अर्थात् तत्र पूर्वं किं भवति प्रविभज्य आत्मनात्मानम् आत्मना आत्मानं प्रविभज्य अन्तः एव आत्मना आत्मानं प्रविभज्य पृथक् विधान् भावान् सृष्ट्वा सर्वेश्वरः सर्वमयः स्वप्ने भोक्ता प्रवर्तते स्वप्ने यः भोक्ता भवति खलु सः स्वयमेव कर्ता कर्म करणं सर्वं भवति अन्तः इति तस्य आशयः सर्वेश्वरः चैतन्यं सर्वमयः स्वप्ने किं भवति सर्वविध भावान् सृष्ट्वा पदार्थान् सृष्ट्वा पृथग्विधान् पदार्थान् सृष्ट्वा आत्मानमेव प्रविभज्य अन्तः एवं भवति तर्हि तत्र एतदुक्तं भवति एतदेकं पैराग्राफ् अस्ति एतदुक्तं भवति जाग्रत अवस्थायां कर्तृकर्मकरण विभागः संभवति बाह्यस्य तदानीं सत्त्वादिति सा प्रविभाग इत्युच्यते स्वप्नावस्थायां तु वाग्रूपं शब्दब्रह्मैव कर्ता कार्यं करणं च तदानीं बाह्यस्य अभावात् सा अविभाग इत्युच्यते इति प्रविभागस्य अविभागस्य च विवरणम् इति सामान्यं तद्विवरणम् अस्ति तत्र तावदेव वक्तव्यमस्ति तर्हि अन्ततो एवमस्ति यथा कर्ता प्रविभागे तया वाचा किं करोति कार्ये प्रवर्तते तथा अविभागे स्वप्नावस्थायां सैव सा वाक्येव
कार्यत्वेन अवतिष्ठते, कार्यत्वरूपेण वर्तते। कार्यत्वं नाम भोक्ता, भोग्यं, भोगः इत्यादि रूपेण स्वयं तत्परिवर्तनं भवति अन्तः इति विभज्य तद्भवति इति आशयः। अस्तु, तत्र विशेषतया एतदेव तत्र अर्थात् अविभागे प्रविभागे इति, प्रविभागे अविभागे उभयत्रापि वागेव अस्ति इति तस्य आशयः। अस्तु, पठित्वा अग्रे गच्छामः। प्रविभागे यथा कर्ता, प्रविभागे यथा कर्ता यथा कर्ता तया कार्ये प्रवर्तते, तया कार्ये प्रवर्तते। अविभागे तथा सैव अविभागे तथा सैव कार्यत्वेनावतिष्ठते। अविभागे तथा सैव कार्यत्वेन अवतिष्ठते। एवम् अग्रिमा कारिका। स्वमात्रा परमात्रा वा स्वमात्रा परमात्रा वा परमात्रा वा श्रुत्या प्रक्रम्यते यथा, भक्त्या त्या प्रक्रम्यते यथा तथैव रूढतामेति, तथैव रूढतामेति तया ह्यर्थो विधीयते। तया अर्थो तया ह्यर्थो विधीयते। पुनरेकवारं। स्वमात्रा परमात्रा वा स्वमात्रा परमात्रा वा श्रुत्या प्रक्रम्यते यथा, श्रुत्या प्रक्रम्यते यथा तथैव रूढतामेति, तथैव रूढतामेति तया ह्यर्थो विधीयते। तया ह्यर्थो विधीयते। एवं। तर्हि अत्र स्वमात्रा परमात्रा वा श्रुत्या प्रक्रम्यते यथा तथैव रूढताम् इति, तया हि अर्थो विधीयते। एतत् प्रपञ्चं पूर्णं शब्दस्य विकारः एव इति उच्यते। सर्वो हि विकारो वाचः एवेति स्वमतं समर्थयते। तत्र एवं तस्य तस्य अवतारिका। सर्वो हि विकारः प्रपञ्चस्य, सर्वो हि विकारः वाचः। प्रपञ्चस्य सर्वेपि विकाराः एषः प्रपञ्चः वाचः विकारः इति सर्वोपि। तत्र आरम्भः अयं प्रपञ्चः इति अध्याहार्यं तन्नास्ति। तत्र अयं प्रपञ्चः स्वमात्रा परमात्रा वा भवतु। स्वमात्रा इत्युक्ते स्वस्वरूपं, परमात्रा इत्युक्ते परस्वरूपम्, इत्युक्ते जीवात्मस्वरूपो भवतु परमात्मस्वरूपो भवतु इत्यर्थः। अयं प्रपञ्चः तत्र पक्षद्वयमस्ति। अयं प्रपञ्चः स्वमात्रा पक्षः अपि अस्ति, स्वमात्रा पक्षः अपि अस्ति, परमात्रा पक्षः अपि अस्ति। अर्थात् अयं प्रपञ्चः जीवात्मस्वरूपः इति केचन, परमात्मस्वरूपः इति केचन। तेन कारणेन उभयं भवतु। अर्थात् अयं प्रपञ्चः स्वमात्रा वा भवतु परमात्रा वा भवतु इति अध्याहारः। तत् यथा श्रुत्या प्रक्रम्यते, तद् यथा श्रुत्या, श्रुत्या इत्युक्ते वाचा, प्रक्रम्यते, प्रक्रम्यते इति प्रत्यायते, आरभते इत्यर्थः। प्रक्रम्यते इत्युक्ते आरभते इत्यर्थः। अर्थात् अयं प्रपञ्चः जीवात्मस्वरूपो वा भवतु परमात्मस्वरूपो वा भवतु,
तथा श्रुत्या प्रक्रम्यते शब्देन तस्य आरम्भः भवति तथैव तथैव तेनैव प्रकारेण स्वात्मरूप वा परमात्मरूपो वा भवति अर्थः अपि रूढतामेति अर्थः अपि अपि शब्देन इति अर्थः अपि अर्थः रूढताम् रूढताम् इत्युक्ते प्रसिद्धिम् इति इत्यर्थः यतः तया वाचा अर्थः विधीयते तया वाचा विधीयते बहु शब्दाः अद्याहार्याः तत्र तथैव अर्थः अपि शब्देन रूढतामेति अर्थः रूढतामेति इति अस्ति अर्थः अपि शब्देन रूढतामेति इति अस्माभिः अद्याहार्यम् अपि शब्देन इति रूढतामेति इत्युक्ते प्रसिद्धिं प्राप्नोति इत्यर्थः स्वरूपं प्राप्नोति इत्यर्थः यतः येन कारणेन इत्युक्ते यतः तया यतः इति ब्राकेट् तया वाचा इति ब्राकेट् तया इत्युक्ते तया वाचा तेन शब्दस्वरूपेण विधीयते इति अस्ति विधीयते विधीयते इत्यस्य पूर्वम् अर्थः इति ब्राकेट् मध्ये अर्थः विधीयते तत्र पश्यतु पक्षद्वयं स्वमात्रा पक्षः परमात्रा पक्षः इति दार्शनिकेषु द्वैविध्यम् केचन एतत् जगत् जीवात्मस्वरूपम् इति कथयन्ति इति स्वमात्रा पक्षः परमात्रा पक्षः दार्शनिकाः एतत् जगत् परमात्मस्वरूपम् इति कथयन्ति यदा अग्नेः अग्निस्फुलिङ्ग इव अग्नेः अग्निस्फुलिङ्ग इव परमात्मनः एतस्य जगतः सृष्टिः इति केचन वदन्ति परमात्मवादिनः अग्नेः तदनन्तरं तस्य अग्निकणस्य अग्नेः किं भवति अग्निः भवति इति अग्नेः एवं अग्नेः तस्य यः अग्निकणः भवति अंगारः इति उच्यते तस्य च एक एव गुणः भवति अग्नेः गुणः एव तस्य अंगारे अपि भवति तस्य भेदः नास्ति तस्मात् उभयमपि यदा परमात्मा अनन्तरं परमात्मनः अन्य जगत् इत्युक्ते परमात्मनः गुणः कुत्र अपि भवति परमात्मनः गुणः तस्मात् उत्पन्ने जगति अपि भवति प्रपञ्चे अपि भवति प्रपञ्चस्य उत्पत्तिः कुतः भवति परमात्मनः इति तर्हि परमात्मनः गुणः कुत्र भवति प्रपञ्चे भवति यदा अग्नेः अपर अग्निकणस्य उत्पत्तिः अग्नि तर्हि अग्नेः गुणः तत्रापि अस्ति एवं परमात्मनः गुणः तत्रापि भवति तदपि परमात्मस्वरूपं भवति इति अस्ति तस्मात् एतस्य सृष्टेः मूलं नाम श्रुतिमूलकमस्ति इति तत्र तेन सः वदति किम् अत्र कथनस्य आशयः एवमस्ति यथा परमात्मा वा परमात्रा वा भवतु स्वमात्रा वा भवतु यथा श्रुत्या प्रक्रम्यते अर्थात् एतस्य प्रपञ्चस्य आरम्भः नाम शब्देन श्रुत्या इति शब्देन वाचा तथैव एवं तथा भवति तथैव अर्थः अपि रूढतामेति वचसा शब्देन रूढतामेति प्रसिद्धिं प्राप्नोति तया वाचा किं भवति तया वाचा विधीयते अर्थात्मक वस्तु समूहः अपि विधीयते
अर्थात् शब्दादेव शब्देनैव अर्थसमूहः अपि जायते इत्यर्थः। तद्विना न भवति, तदेव अर्थो विधीयते इत्युक्ते बुद्धौ आरोप्यते इत्यर्थः। तत्र पश्यतु, अत्र अस्ति तया वाचा अर्थः विधीयते इत्युक्ते बुद्धौ आरोप्यते। अरे शब्दः नास्ति चेत् अर्थावगमनमेव न भवति खलु। शब्देन किं भवति? अर्थः विधीयते, शब्देन अर्थः बुद्धौ आरोप्यते। यदि शब्दः नास्ति, अर्थस्य बुद्धौ आरोपः कथं भवति? वयं चिन्तयितुमपि न शक्नुमः। तदेव सः उक्तवान् तया वाचा अर्थः विधीयते इत्यर्थः, बुद्धौ आरोप्यते इत्यर्थः इति तस्य अन्वयः। पुनरेकवारम् अन्वयं पश्यामः। अयं प्रपञ्चः ब्राकेट् स्वमात्रा परमात्रा भवतु, तत् यथा आरभ्यते, अर्थात् यदा प्रपञ्चः शब्देन यदा आरभते तथैव, यदा प्रपञ्चः यदा आरभते तथैव अर्थः अपि शब्देन रूढताम्। यतः तया वाचा किं भवति? अर्थः विधीयते, अर्थस्यापि विधानं भवति, बुद्धौ आरोप्यते इत्यर्थः। तावदेव। स्वमात्रा परमात्रा वा स्वमात्रा परमात्रा वा श्रुत्या प्रक्रम्यते यथा श्रुत्या प्रक्रम्यते यथा तथैव रूढतामेति तथैव रूढतामेति तया ह्यर्थो विधीयते। तया तया ह्यर्थो विधि विधीयते। यते